श्री विष्णु सहस्रनाम स्तोत्रम्। ओम विश्वस्मै नमः। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृत्भूतभृत्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोचर एव च योगो योगविदां नेदा प्रधानः पुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता दातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टस्त्रविरो ध्रुवः अग्राख्यः शाश्वतः कृष्णो लोकिताक्षप्रदर्दनः प्रभुदिस्त्रितगुप्ताम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी तन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञकृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अगः संवत्सरोऽप्यालप्रत्ययः शर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमना सत्यः समात्मा संविदः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहिशिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतस्ताणुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविकविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंश्चतुर्भुजः प्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिर्पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरोज्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेदो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महात्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् नमेयात्मा महात्रिदृक् महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविताम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुदभः पद्मनाभः प्रजापतिः अमृद्युः सर्वदृक्सिंहः सन्तादा सन्तिमां स्थिरः अजो दुर्मशनः शास्ता विश्रुतात्मा शुरारिहा गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः निमिषो निमिषश्रग्वी वासस्पतिरुदारतीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृतात्मा संवृतः सम्प्रमर्तनः अगः संवर्तको वह्निरनिलोधरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषभर्वा वृषोदरः वर्धनो वर्तमानस्य विविक्तश्रुतिसाहरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः सिपिविष्टप्रकाशनः ओजस्तेजोद्युदितरप्रकाशात्मा प्रधावनः रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रां सुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यपवन्नादः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्त्यरूपस्य सहस्रद्
सच्चिदानन्दजित् इष्टो विष्टशिष्टेष्टशिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रदितप्राणप्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिजनेश्वरः अनुकूलः सदा वर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरभृत् महर्दिर्वृद्धो वृत्तात्मा महाक्षो गरुडध्वजः अतुलः सरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः भिक्षरो रोहितो मार्गो हेतुर्दामोदरः सकः महीधरो महाबाहो वेहवानमितासनः उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परदिक्परमष्पस्तष्टुष्टपुष्टः शुभेक्षणः रामो विरामो विरदो मार्गो नेयो नयो नयः वीरशक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणप्राणदप्रणवपृदुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरतोषजः ऋदुसुदर्शनकालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानुप्रमाणं बीजमव्ययम् अर्धोऽनर्धो महाकोशो महाभोहो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मो युवो महामगः नक्षत्रनेमिर्नक्षत्री श्यामः श्यामः शमीहनः यज्ञयुज्यो महेज्यश्च क्रतुश्चत्रं चदाङ्गदी सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुहृदः सुमुखः सूक्ष्मः सुघोषः सुगतः सुकृत् मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वावनस्व्यवसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सि रत्नगर्भोदनेश्वरः धर्मकृद्धर्मी सतत्सत्सरमक्षरम् अविज्ञातसहस्रांशुर्विदादा कृतलक्षणः गभस्तिनेमिः सत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवपृत्कुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतपृत्पोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृदवः सोमः पुरुजित्पुरुषोत्तमः विनयो जयत्सत्यसन्तो दासार्गः सात्वताम्पतिः जीवो विनयिता साक्षी मुहुन्तो मिदविक्रमः अम्बो निधिरनन्तात्मा महातिशयोऽन्तकः अजो महार्घः स्वाभाव्यो जिदामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मत्रिविक्रमः महर्षिः कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिविधस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्कदिः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितकृष्णो दृढः शङ्कर्षणोच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनाः भगवान् बहः आनन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः धन्वाकण्डपरशुर्तारुणो त्रिविणप्रदः दिवस्पृक् सर्वदृग्व्यासो वासस्पतिरयो निजः त्रिसामासामगः सामनिर्वाणं भेषजं भिषक् सन्न्यासकृत्समच्चान्तो निष्ठा शान्तिपरायणं शुभाङ्गशान्तितसृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषाप्रियः अनिर्वर्ती निवृतात्मा संक्षेप्ता क्षेमकृज्जीवः श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमदाम्बरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गः सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्नसंशयः उदीर्णः सर्वतस्तक्षु रणीसः शाश्वतस्थिरः
பூக்ஷயோ பூக்ஷணோ பூதிர்விஷோகசோகநாசனः அர்ச்சிமானர்ச்சிதः கும்போ விஷுதாத்மா விசோதனः அனிருத்தோ பிரதிதரப்பிரத்யும்னோ மிதவிக்ரமः காலநேமிநிஹாவீரः சௌரशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्यवपुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्तनः ब्राह्मवित् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजो महारगः महाकृतिर्महायज्वा महायज्ञो महाहविः तव्यस्तवः प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरीदा पुण्यपुण्यकीर्तिरणामयः मनोजवस्तीर्थकरो वसुरेदा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गदिः सत्कृतः सत्ता सत्पूदिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूदावासो वासुदेवः सर्वासुनिलयो नलः दर्भः दर्पदो दृप्तो दुर्तरोतापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेहमूर्तिरव्यक्तः सदमूर्तिः सदाननः एको नैकः स वक्कः किं यत्तत्पदमनुत्तमं लोहबन्धुर्लोहनादो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्कः सन्तनाङ्कदिः वीरः विषमः शून्यो कृदासूरसलत्सलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकतृक् सुमेधो मेधजो धन्यः सत्यमेधातराधरः तेजो वृषोद्युदितरः सर्वः शस्त्रप्रदाम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः सदुर्मूर्तिः सदुर्बाहुः सदुर्व्यूहः सदुर्गतिः सदुरात्मा सदुर्भावः सदुर्वेदविदेकपात् समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा सुपाङ्गो लोकसारङ्गस्तुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्गो वाजनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वागीश्वरेश्वरः महाकृदो महाकर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्दप्रजन्यः पावनो निलः अमृतांशोममृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृदः सिद्धश्चतुर्जिच्चतुर्धावनः न्यग्रोधो तुम्बरो सत्त्वश्चाणूरान्ध्रनिषूदनः सहस्राक्षिः सप्तजिह्वः सप्तैता सप्तवाहनः अमूर्तिरणकोचिन्त्यो भयकृत्भयनाशनः अनुर्बृहत्कृतस्थूलो गुणनिर्गुणो महान् अतृतस्वस्तृतस्वाप्य प्राक्वंसोवंसवर्धनः भारपृत्कदितो योगी योगी सर्वकामदः आश्रमणक्षमणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसगो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियाहोर्ह प्रियकृत् प्रीतिवर्धनः विहाय सकतिर्ज्योतिः सुरुषिर्हुदभुक् विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुदभुक् सुखतो नैकजोऽग्रजः अनिर्विण्णः सदामश्री लोकाधिष्ठानमद्भुतः सनातनदमः कपिलः कविरव्ययः स्वस्ति दक् स्वस्ति दृक् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रमयूजितशासनः सप्ताधिकः सप्तसखः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिनाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उद्धारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरहारशनः सन्दो जीवनपर्यवस्थितः
अनन्तरूपो नन्दश्रीजितमन्युत्पयाभयः सदुरश्रो कबीरात्मा विदिशो व्याधिशोऽतिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्कदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दादा पुष्पहासप्रजागरः ऊर्ध्वगः सत्पथासारः प्राणदः प्रणवप्पनः प्रमाणं प्राणनिलयः प्राणप्रत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिकः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामगः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञकृत्यज्ञी यज्ञभुक्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नादयेव च आत्मयोनिस्वयं जातो वैकानः सामगायनः देवकीनन्दनसृष्टासिधी सप्पापनासनः शङ्खबृन्नन्दकी चक्री शार्ङ्गधन्वागदाधरः रदाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नम इति वनमाली गदी शार्ङ्गी चङ्गी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदी शार्ङ्गी चङ्गी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदी शार्ङ्गी चङ्गी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु श्रीवासुदेवो विरक्षतु ॐ नम इति।